श्रीदत्तात्रेयस्तोत्रं नारदपुराणम् अस्य श्रीदत्तात्रेयस्तोत्रमहामन्त्रस्य भगवान् नारदृषिः अनुष्टुप्छन्दः श्रीदत्तः परमात्मा देवता श्रीदत्तप्रीत्यर्थे जपे विनियोगः ध्यानं जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं अहं भजे स्तोत्रं जगदुत्पत्तिकर्त्रे च स्थितिसंहारहेतवे भवपाशविमुक्ताय दत्तात्रेय नमोस्तु जराजन्मविनाशाय देहशुद्धिकराय च दिगम्बरदयामूर्ते दत्तात्रेय नमोस्तु ते कर्पूरकान्तिदेहाय ब्रह्ममूर्तिधराय च वेदशास्त्रपरिज्ञाय दत्तात्रेयनमोऽस्तु ह्रस्वदीर्घकृशस्थूलनामगोत्रविवर्जित पञ्चभूतैकदीप्तायनस्तु यज्ञभोक्त्रे च यज्ञाय यज्ञरूपधराय च यज्ञप्रियाय सिद्धाय दत्तात्रे अनमोस्तुते आदौ ब्रह्मा मध्ये अन्ते देवः सदाशिवः मूर्तित्रयस्वरूपाय दत्तात्रे नमोस्तुते भोगालयाय भोगाय योगयोग्याय धारिणे जितेन्द्रियजितज्ञाय दत्तात्रे अनमोऽस्तुते दिगम्बराय दिव्याय दिव्यरूपधराय च सदोदितपरब्रह्म दत्तात्रेय नमोऽस्तु ते जम्बूद्वीपे महाक्षेत्रे मातापुरविवासिने जयमानसतां देव दत्तात्रेय नमोऽस्तु ते भिक्षाटनं गृहे ग्रामे पात्रं हेममयङ्करे नानास्वादमयी भिक्षा दत्तात्रेय अनमोस्तु ते ब्रह्मज्ञानमयी मुद्रा वस्त्रे चाकाशभूतले प्रज्ञानघनबोधाय दत्तात्रेऽनमोऽस्तुते अवधूतसदानन्द परब्रह्मस्वरूपिणे विदेहदेहरूपाय दत्तात्रेय अनमोस्तु ते सत्यरूपसदाचार सत्यधर्मपरायण सत्याश्रयपरोक्षाय दत्तात्रे अनमोऽस्तु ते शूलहस्तगदापाणे वनमाला सुकन्धर यज्ञसूत्रधरब्रह्मन् दत्तात्रेऽनमोऽस्तु ते क्षराक्षरस्वरूपाय परात्परतराय च दत्तमुक्तिपरस्तोत्र दत्तात्रे अनमोस्तु ते दत्तविद्याढ्यलक्ष्मीश दत्तस्वात्मस्वरूपिणे गुणनिर्गुणरूपाय दत्तात्रे अनमोस्तुते, दत्त दत्त दत्ता अनमोस्तुते। फलश्रुतिः शत्रुनाशकरं स्तोत्रं ज्ञानविज्ञानदायकं सर्वपापशमं याति दत्तात्रेय अनमोऽस्तु ते इदं स्तोत्रं महादिव्यं दत्तप्रत्यक्षकारकं दत्तात्रेयप्रसादा च नारदेन प्रकीर्तितम् इति श्रीनारदपुराणे श्रीनारदकृतश्रीदत्तात्रेयस्तोत्रं सम्पूर्णम् गुरुदेवदत्त।